श्रीवेङ्कटेशसहस्रनामस्तोत्रम्। श्रीवसिष्ठ उवाच भगवन् केन विधिना नामभिर्वेङ्कटेश्वरम् पूजयामास तं देवं ब्रह्मा तु कमलैः शुभैः। पृच्छामि तानि नामानि गुणयोगपराणि किम् मुख्यवृत्तीनि किं ब्रूहि लक्षकाण्यथवा हरेः। नारद उवाच नामान्यनं तानि हरे गुणयोगानि कानिचित् मुख्यवृत्तीनि चान्यानि लक्षकाण्यपराणि च। परमार्थैः सर्वसिद्धैरेको ज्ञेयः परः पुमान् आदिमध्यान्तरहितस्त्वव्यक्तोऽनन्तरूपभृत् चन्द्रार्कवह्निवाव्याद्याग्रहक्षाणि नभोदिशः अन्वयव्यतिरेकाभ्यां सन्ति नो सन्ति यन्मतेः। तस्य देवस्य नाम्नां हि पारं गन्तुं हि कक्षमः तथापि चाभिधानानि वेङ्कटेशस्य कानिचित्। ब्रह्मगीतानि पुण्यानि तानि वक्ष्यामि सुव्रत यदुच्चारणमात्रेण विमुक्ताशुः परं व्रजेत्। वेङ्कटेशस्य नाम्नां हि सहस्रस्य ऋषिर्विधिः छन्दोऽनुष्टुप् तथा देवः श्रीवत्साङ्को रमापतिः। बीजभूतस्तथोङ्कारो ह्रीं क्लीं शक्तिश्च कीलकम् ॐ नमो वेङ्कटेशाय इत्यादिर्मन्त्रोऽत्र कथ्यते। ब्रह्माण्डगर्भः कवचमस्त्रं चक्रगदाधरः विनियोगोऽभीष्टसिद्धौ हृदयं सामगायनः। अस्य श्रीवेङ्कटेशसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीवत्साङ्को रमापतिर्देवता। ॐ बीजं ह्रीं शक्तिः क्लीं कीलकं ब्रह्माण्डगर्भ इति कवचं चक्रगदाधर इत्यस्त्रं सामगानमिति हृदयम्। ॐ नमो वेङ्कटेशायेत्यादिर्मन्त्रः श्रीवेङ्कटेशप्रीत्यर्थे जपे विनियोगः। ध्यानम् भास्वच्चन्द्रमसौ यदीयनयने भार्या यदीया रमा यस्माद्विश्वसृडप्यभूत्यमिकुलं यद्ध्यानयुक्तं सदा। नाथो यो जगतां नरेन्द्रदुहितुर्नाथोऽपि यद्भक्तिमान् तातो यो मदनस्य यो दुरितः तं वेङ्कटेशं भजे। ऊर्ध्वौ हस्तौ यदीयौ सुररिपुदलने बिभ्रतौ शङ्खचक्रे सेव्यावङ्घ्रे स्वकीयावभिदधतरो दक्षिणो यस्य पाणिः तावन्मात्रं भवाब्धिं गमयति भजतामूरुगो वामपाणिः। श्रीवत्साङ्कश्च लक्ष्मीर्यदुरसिलसतस्थं भजे वेङ्कटेशम् इति ध्यायन् वेङ्कटेशं श्रीवत्साङ्कं रमापतिं। वेङ्कटेशो विरूपाक्ष इत्यारभ्य जपेत्क्रमात् वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृट् विश्वसंहर्ता विश्वप्राणो विराट्वपुः शेषाद्रिनिलयो शेषभक्तदुःखप्रणाशनः शेषस्तुत्यः शेषसायी विशेषज्ञो विभुः स्वभुः। विष्णुर्जिष्णुश्च वद्धिष्णुरुत्सहिष्णुः सहिष्णुकः भ्राजिष्णुश्च ग्रसिष्णुश्च वद्धिष्णुश्च भरिष्णुकः। कालयन्ता कालगोप्ता कालः कालान्तकोऽखिलः कालगम्यः कालकण्ठवन्द्यः कालकलेश्वरः शम्भुः स्वयम्भूरम्भोजनाभिः स्तम्भितवारिधिः अम्भोदिनन्दिनी जानिः सोणाम्भोजपदप्रभः कम्बुग्रीवः शम्बरारीरूपः शम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः गुणवान् गुणगम्यश्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत् सर्वसुगुणो गुणभासकः परेशः परमात्मा च परं ज्योतिः परागतिः परं पदं वियद्वासः पारम्पर्यशुभप्रदः
ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृट्ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सत्यव्रतार्थसन्तुष्टः सत्यरूपी झुषाङ्गवान् सोमकप्राणहारी च नीताम्नायोऽब्धिसञ्चरः देवासुरवरस्तुत्य पतन्मन्दरधारकः धन्वन्तरि कच्छपाङ्गः पयोनिधिविमन्थकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षःसन्दोहभञ्जनः हिरण्याक्षविदारी च यज्ञो यज्ञविभावनः यज्ञेयोर्वे समुद्धत्ता लीलाक्रोडः प्रतापवान् दण्डकासुरविध्वंसी वक्रदंश्रक्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्कनेत्रः षड्गुणवैभवः श्वेतघोनीघूर्णितभ्रूर्घुर्घुरध्वनिविभ्रमः ग्राघेयान्नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदेधितिः ज्वालाकराळवदनो महोल्काकुलवीक्षणः सटानिर्भिन्नमेघौघो दंष्ट्रारुव्याप्तदिक्तटः उच्छ्वासाकृष्टभूतेशो निःश्वासत्यक्तविश्वसृट् अन्तर्भ्रमज्जगद्गर्भो नन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीमः शिरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नखः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्य सिद्धसाध्यप्रपूजितः लक्ष्मी नृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गे खेटी महेश्वासी कपाली मुसलीहली पाशी शूली महाबाहुज्वरज्ञो रोगलुण्ठकः मौञ्जीयुक्छात्रकोदण्डी कृष्णाजिनधरो वटुः अधेतवेदो वेदान्तोद्धारको ब्रह्मनैष्ठिकः अहीनशयनप्रेत आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेश्मप्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावलिविमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमस्वाघ्रिनखभिन्नाण्डखत्परः पश्चातवाहिनीधारा पवित्रितजगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोचितः सुरराज्यप्रदः शुक्रमदः उत्सुगतीश्वरः जामदग्न्यकुठारी च कार्तवीर्यविदारणः रेणुकाया शिरोहारी दुष्टक्षत्रियमर्दनः वक्षस्फीतानशीलश्च धनुष्मान् ब्रह्मवित्तमः अत्युदग्रः समग्रश्च न्यक्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः ताटकारी सुबाहुज्ञो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभासंस्था ईशचापप्रभञ्जनः जानकी परिणीता च जनकाधीशसंस्तुतः जमदग्नितनुजातयोद्धा योध्याधिपाग्रणीः पितृवाक्यप्रतिपालस्त्यक्तराज्यः स लक्ष्मणः ससीतश्चित्रकूटस्थो भरताहितराजकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधः अगस्त्यमुख्यमुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरश्चाक्षयसायकः खरान्तको दूषणारिस्त्रिशिरस्करिपुरुषः ततः शूर्पणखानासाच्छेत्ता वल्कलधारकः जटवान् पर्णशालास्थो मारीचबलमर्दकः पक्षिरात्कृतसंवादो रवितेजा महाबलः शबर्यानेतफलभुक् हनूमत्परितोषितः सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः
सप्ततालसमुच्छेत्ता वालिहृत्कपिसंवृतः वायुसूनुकृता सेवस्त्यक्तपम्पकुशासनः उदन्वत्तीरगशूरो विभीषणवरप्रदः सेतुकृत्यैत्यः प्राप्तलङ्कोऽलङ्कारवान् स्वयम् अतिकायशिरश्चेत्ता कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशस्सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्य स्वामितीर्थनिवासकः लक्ष्मीसरकेळिलोलो लक्ष्मीसोलोकरक्षकः देवकी गर्भसम्भूतो यशोदीक्षणलालितः वसुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुज कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसम्भत्ता तृणावत्तविनाशनः गर्कारोपितनामाङ्को वासुदेवो यथोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रनखभूषश्च वत्सजिद्वत्सवत्थनः क्षीरसारासनरतो दधिभाण्डप्रमथनः नवनीतापहत्ता च नीलनीरदभासुरः अभीरधृष्टदौर्जन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकूबरशापां तु गोधूळिच्चुरिताङ्गकः गोसङ्घरक्षकश्रीशो वृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निः शकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः खरजिच्चण्डदीधितिः तालपद्मफलाशे च काळीयफणिदर्पः नागपत्नी स्तुतिप्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाथो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजाचितः मुनिपत्न्या हृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनात्रिसन्धर्ता सङ्क्रन्दनतमोपः सदुद्यानविलासी च रासक्रीडापरायणः वरुणाभ्यर्चितो गोपी प्रार्थितः पुरुषोत्तमः अक्रूरस्तुतिसम्प्रेतः कुब्जा यौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्या कंसग्रीवानिकृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमिखलद्वेषे मुचुकुन्दवरप्रदः साल्वसेवितदुर्धर्षराजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनककामी प्रद्युम्नो द्वारकाधिपः मन्याहर्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दी प्रथिता राम केलिर्कुञ्जावतंसकः मन्दारसुमनोभास्वान् सचीशाभीष्टदायकः सत्राजिन्मानसोल्लासे सत्याजानि स्वभावः शतधन्वहरसिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियसुभद्राया भ्राता नाग्नाजिते विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मी प्रणयभाषावान् मित्रविन्दाधिपोभयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदातृष्टचरितो देवेशो विश्वराट्कुरुः बाणबाहुविदारश्च तापज्वरविनाशकः उपोद्धर्षयिता व्यक्तः शिववाक्तुष्टमानसः महेशज्वरसंस्तुत्य शीतज्वरभयान्तकः मृगराजोद्धारकश्च पौण्ड्रकादिवधोद्यतः विविधारिच्छलोद्विग्नब्राह्मणेषु दयापरः
जरासन्धबलद्वेषे केशिदैत्यभयङ्करः चक्रे चैत्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः विर्भोक्ता स्निग्धाङ्गः शुभलक्षणः धानाभक्षणसम्प्रेतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवस्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरश्चेत्ता कृष्णासखः स्वराट् वैजयन्ती प्रमोदे च बर्हिबर्हविभूषणः पार्थकौरवसन्धानकारे दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च निराभासो निरामयः जगन्मोहकधर्मे च दिग्वस्त्रो दिक्पतेश्वरः कल्के म्लेच्छपहत्ता च दुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारे च चातुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृत्युगभासकः कामारिः कामकारे च निष्कामः कामिकार्थदः भर्गो वरेण्यः सवितुः साङ्घ्ये वैकुण्ठमन्दिरः हयग्रीवः कैटभारिः ग्राहज्ञो गजरक्षकः सर्वसंशयविच्छेत्ता सर्वभक्तसमुत्सुकः कपर्दी कामहारी च कलाकाष्ठा स्मृते धृतिः अनादिरप्रमेयौ च प्रधानः सन्निरूपकः निर्लेपो निःस्पृहो सङ्गो निर्भयो नीतिपारगः निष्प्रेषो निष्क्रियः शान्तो निष्प्रपञ्चो निधिर्णयः कर्म्यकर्मे विकर्मे च कर्मेप्सु कर्मभावनः कर्माङ्गकर्मविन्यासो महाकर्मी महाव्रती कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदः शुचिः तप्ता जप्ता क्षमालावान् गन्ता नेता लयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टा वेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधि शुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत्परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधि स्थिरविज्ञानस्थिरप्रज्ञस्थिरासनः स्थिरयोगस्थिराधार स्थिरमार्गस्थिरागमः निःश्रेयसो निरीहोऽग्निर्निरवद्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तधृक् अनन्तवक्त्रोऽनन्ताङ्गोऽनन्तरूपो ह्यनन्तकृत् ऊध्वरेता ऊध्वलिङ्गो ह्यूध्वमूर्ध्वोध्वशाखकः ऊध्वरक्षी च ह्यूध्वजालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महानणीयं गरिमा सुषमा चित्रमालिकः नभसृष्णभसो ज्योतिर्नभस्वान्निर्नभा नभः अभुर्विभुः प्रभुः शम्भुर्महीयान्भुर्भुवाकृतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रतः सत्यपरः सत्यसन्धः सतां गतिः सत्येशः सत्यसङ्कल्पः सत्यचारित्रलक्षणः अन्तश्चरो ह्यन्तरात्मा परमात्मा चिदात्मकः रोचनो रोचमानश्च साक्षी सौरिज्जनार्दनः मुकुन्दो नन्दनिष्पन्दः स्वर्णबिन्दुः पुरन्दरः अरिन्दमः सुमन्दश्च कुन्दमन्दारहासवान् स्यन्दनारूढचन्द्राङ्गो ह्यानन्दीनन्दनन्दनः अनसूयानन्दनोत्रिनेत्रानन्दः सुनन्दवान् शङ्खवान् पङ्कजकरः कुङ्कुमाङ्को जयाङ्कुशः अम्भोजमकरन्दाढ्यो निष्पङ्को गरुपङ्किलः
इन्द्रश्चन्द्ररथश्चन्द्रोतिचन्द्रश्चन्द्रभासकः उपेन्द्र इन्द्रराजश्च वागीन्द्रश्चन्द्रलोचनः प्रत्यक्पराक्परं धाम परमार्थः परात्परः अपारवाक्पारगामी पारावारः परावरः सहस्वानर्थदाता च सहनः साहसी जयी तेजस्वी वायुविशिखी तपस्वी तापसोत्तमः ऐश्वर्योद्भूतिकृद्भूतिरैश्वर्याङ्गकलापवान् अम्भोधिसायी भगवान् सर्वज्ञः सामपारगः महायोगी महाधीरो महाभोगी महाप्रभुः महावीरो महातुष्टिर्महापुष्टिर्महागुणः महादेवो महाबाहुर्महाधर्मो महेश्वरः समीपगो दूरगामी स्वर्गमार्गनिरर्गलः नगो नगधरो नागो नागेशो नागपालकः हिरण्मयस्वर्णरेता हिरण्याचिर्हिरण्यदः गुणगण्यः शरण्यश्च पुण्यकीर्तिः पुराणगः जन्यभृच्जन्यसन्नद्धो दिव्यपञ्चायुधो वशी दौर्जन्यभङ्गपज्जन्यः सौजन्यनिलयोलयः जलन्धरान्तको भस्मदैत्यनाशी महामनाः श्रेष्ठस्रविष्ठो द्रागिष्ठो गरिष्ठो गरुडध्वजः ज्येष्ठो दृढिष्ठो वर्षिष्ठो ध्रागीयान् प्रणवः फणी सम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेधा बलवान् जीवनं बली स्मर्ता श्रोता विकर्ता च ध्याता नेता समो समः पोता पोता महावक्ता रन्ता मन्ता खलान्तकः दाता ग्राहयिता माता नियन्तानन्तवैभवः गोप्ता गोपयिता हन्ता धर्मजागरिताधवः कर्ता क्षेत्रकरक्षेत्रप्रदक्षेत्रज्ञात्मवित् क्षेत्रे क्षेत्रहरक्षेत्रप्रियक्षेमकरो मरुत् भक्तिप्रदो मुक्तिदाये शक्तिदो युक्तिदायकः शक्तियुङ्मुक्तिकस्रग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोचि रत्नगर्भाश्रयः शुचिः रत्नसानुनिधिर्मौळिरत्नभारत्नकङ्कणः अन्तर्लक्ष्योऽन्तरभ्यासी चान्तध्येयोजितासनः अन्तरङ्गोदयावां च ह्यन्तर्मायो महार्णवः सरससिद्धरसिकसिद्धिः साध्यः सदा गतिः आयुप्रदो महायुष्मानच्चिष्मानोषधीपतिः अष्टश्रीरष्टभागोष्टककुप्याप्तयशोव्रती अष्टापदः सुवर्णाभो ह्यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णः सम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरसिवध्यातपदाम्बुजः दाक्षायणीव च स्तुष्टो दूर्वासो तृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्तिविभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीपदत्ताम्बुजस्रग्वी श्रीकेळिश्रीनिधिभवः श्रीप्रदो वामनो लक्ष्मीनायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृसौख्यप्रदर्शकः अगस्त्यस्तुतिसम्पृष्टो दर्शिताव्यक्तभावनः कपिलाचिः कपिलवान् सुस्नाताघविपाटनः वृषा कपिः कपिस्वामी मनोन्तस्थितविग्रहः वह्निप्रियोत्थसम्भाव्यो जनलोकविधायकः वह्निप्रभो वह्नितेजा शुभाभीष्टप्रदो यमी वारुणक्षेत्रनिलयो वरुणो वारणाचितः वायुस्थानः
कृतावासो वायुगो वायुसंभृतः यमान्तकोऽभिजननो यमलोकनिवारणः यमिनामग्रगण्यश्च संयमीयमभावितः इन्द्रोद्यानसमीपस्थ इन्द्रधृद्विषयप्रभुः यक्षराट्सरसीवासो यक्षय्यनिधिको सत्कृत् स्वामितीर्थकृतावास स्वामिध्येयो यथोक्षजः वराहाद्यष्टतीर्थापि सेविताङ्घ्रिसरोरुहः पाण्डुतीर्थाभिषिक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तः करुणारूढः श्वेतवाहनसख्यवान् नकुलाभयदो मात्री सह देवाभिवन्दितः कृष्णासपथसन्धाता कुन्ती स्तुतिरतोदमी नारदादिमुनिस्तुत्यो नित्यकर्मपरायणः दर्शिताव्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नायी सरस्वत्यम्बुसेवितः तुम्बुरोदकसंस्पर्शजनचित्ततमोपः मत्स्यवामनकूर्मादितीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यसरस्तीर्थजलसेचनतर्पितः पापापहारिकीलालसुन्नाताघविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेषः सुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियं वदो महाकुक्षिरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधारा भूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयकराचितः अञ्जनाद्रिनिवासश्च मुञ्जकेशः पुरन्दरः किन्नरद्वयसम्बन्धिबन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकायप्रभेत्ता च क्रीडनाचारसम्भ्रमः सौवच्चलेयविन्यस्तराज्यो नारायणप्रियः दुर्मेधो भञ्जकप्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्चेत्ता भद्रक्षेत्री सुभद्रवान् मृगयाक्षीणसन्नाः शङ्खराजन्यतुष्टिदः स्थाणुस्थो वैणतेयाङ्गभावितो ह्यशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्छटाभास्वद्विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनवरीवृतः जाह्नव्यादिनदीसेव्यः सुरेशाद्यभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोद्गायनप्रियः राकेन्दुसङ्काशनखः कोमलाङ्घ्रिसरोरुरः कच्छपप्रपदः कुन्दगुल्फकः स्वच्छकूर्परः मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेकलः प्रोल्लसच्छुरिकाभास्वत्कटिदेशः शुभङ्करः अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः मन्दारचाम्पेयमाली रत्नाभरणसंहृतः लम्बयज्ञोपवीते च चन्द्रश्रीखण्डलेपवान् वरदोभयदश्चक्रे शङ्खे कौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मी संश्रितहृत्तटः नीलोत्पलनिभाकारः शोणाम्भोजसमाननः कोटिमन्मथलावण्यश्चन्द्रिकास्मितपूरितः सुधा स्वच्छोत्वपुण्ड्रश्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणस्वच्छो मौलिशोभाविराजितः पद्मस्थः पद्मनाभश्च सोममण्डलगोबुधः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपते भूमिजानिश्च विमलाद्यभिसंवृतः जगत्कुटुम्बजनिता रक्षकः कामितप्रदः अवस्थात्रययन्ता च विश्वतेजस्वरूपवान् ज्ञप्तिज्ञेयो
ज्ञानगम्यो ज्ञानातीतः सुरातिगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नमः इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतं नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनं श्रवणात् सर्वदोषज्ञं रोगज्ञं मृत्युनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाहिविषविच्छेदिज्वरापस्मारभञ्जनं शत्रुक्षयकरं राजग्रहपीडानिवारणं ब्रह्मराक्षसकूष्माण्डभेतालभयभञ्जनं विद्याभिलाषे विद्यावान् धनार्थी धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महाशयाः पुत्रार्थी सुगुणान् पुत्रान् लभेतायुष्मतस्ततः सङ्ग्रामे शत्रुविजये सभायां प्रतिवादिजित् दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सकृत् वैकुण्ठवासी भगवत्शत्रुशो विष्णुसन्निधौ कल्हारपूजनान्मासाद्वितीय इव यक्षराट् नीलोत्पलाचनात् सर्वराजपूज्यः सदा भवेत् हृत्संस्थितैर्नामभिस्तु भयादृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति त्रिसन्ध्यं यो जपे नित्यं सम्पूज्य विधिना विभुं त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशो यमे मासादलक्ष्मीनाशः स्यात् द्विमासात् स्यान्नरेन्द्रतां त्रिमासान् महदैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन्यो न कर्मपूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतस्वस्वं स्वकीयकं चाञ्चल्यचित्तो चाञ्चल्यं मनस्वास्थ्यं च गच्छति आयुरारोग्यमैश्वर्यं ज्ञानं मोक्षं च विन्दति सर्वान् कामानवाप्नोति शाश्वतं च पदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः इति श्रीब्रह्माण्डपुराणे वसिष्ठनारदसंवादे श्रीवेङ्कटाचलमाहात्म्ये श्रीवेङ्कटेशसहस्रनामस्तोत्रं समाप्तम्। ॐ श्रीवेङ्कटेशाय नमः। ॐ श्रीवेङ्कटेशाय नमः। ॐ श्रीवेङ्कटेशाय
नमः ॐ श्री वेङ्कटेशाय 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 नमः ॐ
नमः ॐ श्री वेङ्कटेशाय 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 नमः ॐ श्री वेङ्कटेशाय
नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय नमः ॐ श्री वेङ्कटेशाय